षट्पञ्चाशः सर्गः प्रतिप्रयाणोत्पतनम्। ततस्ताम् शिंशपामूले जानकीम् पर्यवस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तम् प्रस्थितम् सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितम् वाक्यम् हनूमन्तमभाषत। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः। शरैः सुसङ्कुलाम् कृत्वा लङ्काम् परबलार्दनः माम् नयेद्यदि काकुत्स्थः तत्तस्य सदृशम् भवेत्। तद्यथा तस्य विक्रान्तम् अनुरूपम् महात्मनः भवेदाहवशूरस्य तथा त्वम् उपपादय। तदर्थोपहितम् वाक्यम् प्रश्रितम् हेतुसंहितम् निशम्य हनुमांस्तस्य वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्स्थो हरिवृक्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकम् व्यपनयिष्यति। एवमाश्वास्य वैदेहीम् हनुमान् मारुतात्मजः गमनाय मतिम् कृत्वा वैदेहीमभ्यवादयत्। ततः स कपिशार्दूलः स्वामि सन्दर्शनोत्सुकः आरुरोहगिरिश्रेष्ठम् अरिष्टमरिमर्दनः तुङ्गपद्मकजुष्टाभिः नीलाभिर्वनराजिभिः सोत्तरीयमिवाम्भोदैः शृङ्गान्तरविलम्बिभिः बोध्यमानमिव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तमिवोद्धूतैः लोचनैरिव धातुभिः तोयो घनिस्वनैर्मन्त्रैः प्राधीतमिव सर्वतः प्रगीतमपि विस्पष्टैः नानाप्रस्रवणस्वनैः देवदारुभिरत्युच्चैः ऊर्ध्वबाहुमिव स्थितम् प्रपातजलनिर्घोषैः प्राकृष्टमिव सर्वतः वेपमानमिव श्यामैः कम्पमानैः शरद्घनैः वेणुभिर्मारुतोद्धूतैः कूजन्तमिव कीचकैः निःश्वसन्तमिवामर्षात् घोरैराशीविषोत्तमैः निहारकृतगम्भीरैः ध्यायन्तमिव गह्वरैः मेघपादनिभैः पादैः प्रक्रान्तमिव सर्वतः जृम्भमाणमिवाकाशे शिखरैरभ्रशालिभिः कूटैश्च बहुधा कीर्णैः शोभितम् बहुकन्दरैः सालतालाश्वकर्णैश्च वंशैश्च बहुभिर्वृतम् लतावितानैर्विततैः पुष्पवद्भिरलम् कृतम् नानामृगगणाकीर्णम् धातुनिष्यदभूषितम् बहुप्रस्रवणोपेतम् शिलासञ्चयसङ्कटम् महर्षि यक्षगन्धर्व किन्नरोरगसेवितम् लतापादपसम्बाधम् सिंहाद्युषितकन्दरम् व्याघ्रसङ्घसमाकीर्णम् स्वादुमूलफलोदकम् तमारुरोह हनुमान् पर्वतम् प्लवगोत्तमः रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः तेन पादतलाक्रान्ता रम्येषु गिरिसानुषु सघोषाः समशीर्यन्त शिलाश्चूर्णाकृतास्ततः सतमारुह्य शैलेन्द्रम् व्यवर्धत महाकपिः दक्षिणादुत्तरम् पारम् प्रार्थयन् लवणाम्भसः अधिरुह्य ततो वीरः पर्वतम् पवनात्मजः ददर्श सागरम् भीमम् मीनोरगनिषेवितम् समारुत इवाकाशम् मारुतस्यात्मसम्भवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तरम् दिशम् स तदा पीडितस्तेन कपिना पर्वतोत्तमः रराससहतैर्भूतैः प्रविशन् वसुधातलम् कम्पमानैश्च शिखरैः पदद्भिरपि च द्रुमैः तस्योरुवेगोन्मथिताः पादपाः पुष्पशालिनः
निपेतुर्भूतले रुग्णाः शक्रायुधहता इव कन्दरोदरसंस्थानाम् पीडितानाम् महोजसाम् सिंहानाम् निनदो भीमो नभो भिन्दन् हि शुश्रुवे स्रस्तव्याविद्धवसना व्याकुलीकृतभूषणाः विद्याधर्यः समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणा बलिनो दीप्तजिह्वा महाविशाः निपीडितशिरोग्रीवा व्यवेष्टन्तमहाहयः किन्नरो रगगन्धर्व यक्षविद्याधरास्तदा पीडितं तं नगवरम् त्यक्त्वा गगनमास्थिताः स च भूमिधर श्रीमान् बलिना तेन पीडितः सवृक्षशिखरोदग्रः प्रविवेश रसातलम् 10 योजनविस्तारम् 300 धरणाम् समताम् यातः स बभूव धराधरः स लिलङ्घयिषुर्भीमम् सलीलम् लवणार्णवम् कल्लोलास्फालवेलान्तम् उत्पपात नभो हरिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24 संहितायाम् सुन्दरकाण्डे प्रतिप्रयाणोत्पतनम् नाम 56 सर्गः।